ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु शैक्षिकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 32 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे वयं सर्वादौ तत्र जनपदिनां जनपदवत् सर्वं जनपदेन समानशब्दानाम् इति सूत्रस्थं विचारं समापितवन्तः। तत्र व्याख्यायां यानि प्रत्युदाहरणानि उक्तानि, नाम तत्र सूत्रार्थः यः कृतः जनपदस्वामिवाचिनां बहुवचने जनपदवाचिनां समानश्रुतीनां जनपदवत् सर्वं स्यात् प्रत्ययः प्रकृतिश्च। तत्र प्रकृतिश्च इति कुतः उच्यते तदर्थं तत्र उक्तं मद्राणां राजा माद्रः द्वयं मगध इत्यण एवं खलु। तर्हि तत्र भिन्ना प्रकृतिः चेदपि तत्र उञ् प्रत्ययः न भवति, परन्तु अणेव भवति इति तत्र अस्माभिः पठितं। व्याख्यागताः अन्ये च विचाराः तत्र पठिताः। तत्र व्याख्यात्रा उक्तं यत् माद्रः भक्तिः अस्य इत्यर्थे अतिदेशात् माद्रस्य मद्रत्वे सति मद्रुज्योः इति खलु माद्रक् इति सिद्ध्यति। माद्रक् इति रूपं तत्र प्रकारान्तरेण साधितवान् व्याख्याता। ततः परं विशिष्टः अर्थः कश्चन अस्माभिः तत्र आरब्धः तेन प्रोक्तम् इति। तत्र पाणिनिना प्रोक्तं पाणिनीयम् इति रूपं साधितं। पाणिनिना प्रोक्तम् इत्यस्मिन् अर्थे यथा विहितः प्रत्ययः, यथा विहितं प्रत्ययः अत्र छ प्रत्ययः वृद्धाच्छः इत्यनेन प्राप्तः। तदनन्तरं सूत्रम् अस्माभिः पठितं तित्तिरिवरतन्तु खण्डिकोखाच्छण् इति। तत्र नाम तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। नाम तित्तिरिवरतन्तु खण्डिक उख एभ्यः तेन प्रोक्तम् इत्यस्मिन् अर्थे प्रत्ययाः भवन्ति इति। परन्तु प्रकृते छन्दोब्राह्मणानि च तद्विषयाणि इति सूत्रे या तद्विषयता उक्ता, नाम छन्दोब्राह्मणानि यानि भवन्ति अथवा तद्वाचकानि यानि शब्दस्वरूपाणि तानि तदधीते तद्वेद इति एतदर्थगतप्रत्ययं विना न प्रयोज्यानि तद् स्वीकृत्य एव अत्र अस्माभिः अर्थः स्वीक्रियते, सूत्रस्य अर्थः स्वीक्रियते। तर्हि तत्र क्रमशः उदाहरणानि वयं पश्यामः, दृष्टवन्तः। तित्तिरिणा प्रोक्तम् अधीयते तैत्तिरीयाः इति। एवमेव वरतन्तुना प्रोक्तम् अधीयते वारतन्तवीयाः, खण्डिकेन प्रोक्तम् अधीयते इत्यस्मिन् अर्थे अपि तत्र खाण्डिकीयाः, उखेन प्रोक्तम् अधीयते औखीयाः इति इमानि रूपाणि अस्माभिः गतपाठे साधितानि। ततः अग्रिमं सूत्रम् अस्माभिः तत्र पठितं काश्यपकौशिकाभ्यां ऋषिभ्यां मुनिः इति। तेन प्रोक्तम् इत्यस्मिन् अर्थे एव, अपि च उदाहरणानि तत्र साधितानि। काश्यपेन प्रोक्तम् अधीयते काश्यपिनः इति। कौशिकशब्दमादाय अपि तत्र उदाहरणं वयं दृष्टवन्तः। कौशिकेन प्रोक्तम् अधीयते कौशिकिनः इति तत्र साधितं। तत्र ऋषिवाचकादेव एषा व्यवस्था। ऋषिवाचकः यदि न शब्दः तर्हि तु एषा व्यवस्था न भवति। अतः तत्र व्याख्यात्रा उक्तम् इदानीन्तनेन काश्यपेन प्रोक्तं तु काश्यपीयम् इत्येव भवति इत्यर्थः। ततः सूत्रम् अस्माभिः पठितं, तस्य आरम्भः कृतः, किञ्चित् पठितमपि।
कलापि वैशम्पायनान्तेवासिभ्यश्च इति। तस्य सूत्रस्य अर्थः दृष्टः यत् कलापिनः शिष्याः ये सन्ति तद्वाचकाः च ये शब्दाः वर्तन्ते तादृशात् शब्दात् वैशम्पायनस्य च ये शिष्याः वर्तन्ते तादृशात् च शब्दात् तत्र वैशम्पायनवाचकेभ्यश्च शब्देभ्यः तत्र यथा विहितं नाम तेन प्रोक्तम् अधीयते इत्यस्मिन् अर्थे प्रत्ययाः भवन्ति इति। तेन प्रोक्तम् इत्यस्मिन् अर्थे आदौ भवन्ति, ततः अधीयते इत्यस्मिन् अर्थे अपि प्रत्ययाः भवन्ति इति अस्माभिः तत्र दृष्टम्। ततश्च तत्र वस्तुतः एतावता तु अस्माभिः तत्र उदाहरणेषु कलाप्यन्ते वासिभ्यः एव उदाहरणं दृष्टं वर्तते एकं। हरिद्रुणा प्रोक्तम् अधीयते हारिद्रविणः इति एकम् उदाहरणं दृष्टं। ततः वैशपायनान्तेवासिभ्यः आलम्बिनः इति रूपमेकं साधितं वर्तते। एवं खलु? तत्र व्याख्यायाः अन्तिमा पङ्क्तिः आसीत् इत्थं। कथम्? आलम्बिः कलिङ्गः कमलः ऋचाभः आरुणिः ताण्ड्यः श्यामायनः कठः कलापि इति 9 वैशम्पायनशिष्याः। तत्र आलम्बिशब्दात् अध्येत्रणः प्रोक्ते णिनिः। तत्र प्रोक्तार्थे आदौ णिनि कर्तव्यः, तदनन्तरम् अध्येत्रणः लुक् कर्तव्यः इति वक्तव्यम् इति तत्र किञ्चित् परिष्कारांशः अथवा अवगमनदृष्ट्या परिष्कारांशः अस्माभिः गतपाठे अपि उक्तः। ततः अग्रे उक्तवान् आलम्बिन् शब्दात् अध्येत्रणः प्रोक्ता लुक् इति लुक् इति। आलम्बिन् शब्दः णिनि प्रत्ययान्तः, तस्मात् णिनि प्रत्ययस्य लुकि सति तदिदं रूपं सिद्ध्यति आलम्बिनः इत्यपि अस्माभिः गतपाठे दृष्टम्। ततः च परम् इदानीम् अस्माभिः अग्रे पठनीयं वर्तते। एतत् सूत्रगतः एव कश्चन विशेषः अस्माभिः अधुना पठनीयः वर्तते। तत्र अग्रिमं नाम इदानीं तद्धितेषु शैशिकप्रकरणस्य तत्र 33 पाठः आरब्धः भवति। अस्मिन् 33 पाठे इदानीम् अग्रे सरामः, अग्रिमां पङ्क्तिं सरामः। सा च पङ्क्तिः भवति एवं कथयति। आलम्बिनः कालिङ्गिनः कामलिनः आर्चाभिनः आरुणिनः ताण्डिनः इति। एवं खलु? एते शब्दाः एते शिष्याः वर्तन्ते इति खलु उक्तं? पूर्वं खलु उक्तं, नाम तत्र वैशम्पायनस्य एते शिष्याः। अतः एतैः यत् प्रोक्तं तद् ये अधीयते ते क्रमशः एते भवन्ति। आलम्बिनः इति रूपं तु साधितं। तद्वदेव कलिङ्ग् इत्यपि तस्य खलु शब्दः शिष्यो भवति। अतः कलिङ्गेन प्रोक्तम् अधीयते ये ते कालिङ्गिनः। एवमेव कामलिनः कमलोपि एकः शिष्यः, कमलेन प्रोक्तम् अधीयते ते कामलिनः। तदनन्तरं ऋचाभः इत्यपि खलु एकः शिष्यः। अतः ऋचाभेन प्रोक्तम् अधीयते ते
आर्चभिनः सर्वत्र णिनि प्रत्ययः खलु भविष्यति। आदिवृद्धेः प्रसङ्गः अस्ति णिनेः णित्वात्, ते आर्चभिनः। अरुणोऽपि आरुणिः एकः शिष्यः। तर्हि आरुणिना प्रोक्तम् अधीयते ये ते आरुणिनः। अग्रे वर्तते ताण्ड्यः, ताण्ड्येन प्रोक्तम् अधीयते ये ते ताण्डिनः इति। तर्हि ताण्ड्य इत्यस्मिन् शब्दे कथयति किम्? अत्र आपत्यस्य चिदीयलोपः। नाम ताण्ड्य इत्यस्मात् शब्दात् णिनि प्रत्ययः भवति। तदनन्तरं का स्थितिः जायते? ताण्ड्य णिनि, ताण्ड्य इनि, ताण्ड्य इन, अलोपः ताण्ड्य इन, एवं खलु। तर्हि यकारस्य आपत्यस्य तद्धिते नाति इत्यनेन सूत्रेण लोपो भवति। एवं खलु, ताण्डिन इति अवशिष्यते। ततः तत्र ताण्ड्येन प्रोक्तम् इत्यस्मिन् अर्थे खलु णिनि प्रत्ययः भवति, ताण्डिन इति शब्दः भवति। तस्मात् पुनः तत्र अणप्रत्ययः विधीयते खलु। ताण्डिन इति शब्दात् अणप्रत्ययः। सः कः? तदधीते तद्वेद, यथा तद्विना एतेन प्रयोक्तव्याः इति छन्दोब्राह्मणानि च तद्विषयाणि इत्यत्र उक्तं खलु। अतः तत्र आपत्यस्य च तद्धिते नाति इत्यनेन सूत्रेण यलोपो भवति। नाम ताण्ड्य इत्यत्र यः यकारः तस्य लोपः भवति। तत्तु पूर्वं जातमेव। तर्हि ताण्डिन इति शब्दात् यः विहितः अध्येतृवेदित्रर्थे अण् अथवा अध्येतृवेदित्रण, तस्य प्रोक्ता लुक् इत्यनेन लुक् भवति इति। अपरः अपि एकः शिष्यः आसीत्। कः? श्यामायनः इति। तर्हि श्यामेन प्रोक्तं यत् तद् एवं खलु, अथवा श्यामेन प्रोक्तः वेदः श्यामायनी, एवं खलु। कथं? णिनि प्रत्ययद्वारा। कथं? मूलशब्दः कः? श्यामायन, ततः णिनि प्रत्ययः श्यामायन णिनि, णिनि इत्यस्य इन् अवशिष्यते। पर्जन्यवल्लक्षणवृत्त्या आदिवृद्धिः। श्यामायन इत्यत्र नकारोत्तरवर्तिनः अकारस्य लोपः। श्यामायन् इन्, श्यामायनिन्। ततः अध्येतृवेदितृ अण्, नाम तदधीते तद्वेद इत्यनेन अण्, तस्य अणः प्रकृते प्रोक्ता लुक् इत्यनेन लुक् भवति। अतः श्यामायनिनः इति बहुवचनस्य रूपं भवति। श्यामायनिनः। अत्र तु यलोपप्रसङ्गः नास्ति, एवं खलु। ततः अग्रे कथयति, कठात् तु लुग् वक्ष्यते। कठोपि तस्य एकः शिष्यः अस्ति खलु। श्यामायनः, कठः, कलापी इति नवशिष्याः, इति नववैशम्पायनान्तशिष्याः। कलापी अपि वैशम्पायनस्य शिष्यः। पश्यन्तु, तर्हि वैशम्पायनः कलापिनः गुरुः। नाम कलापि अस्मिन् सूत्रे अपि परिगणितः खलु। कलापि वैशम्पायनान्तेवासिभ्यश्च। तर्हि कलापिनः शिष्याणां विषये अपि अत्र उच्यमानं वर्तते, अपि च वैशम्पायनस्य शिष्याणां विषये अपि उच्यमानं वर्तते। कलापि कश्चन वैशम्पायनस्य शिष्यः वर्तते, एवं खलु। ततः पूर्वं कठ इति अस्ति, तत्र कठविषये कथयति। कठात् लुग् वक्ष्यते। नाम कठ इति शब्दात् लुक् कथयिष्यते, परन्तु अग्रे कथयति कलापिनस्त्वण् वक्ष्यते। तर्हि कलापिनः तु अण् वक्ष्यते इति यदि कथयति, न, कठाद् यल्लुग् वक्ष्यते तत्तु कठचरकार्लुक् इत्यत्रैव द्रक्ष्यामः। अग्रे वक्ष्यते तत्।
परन्तु कथयति अग्रे कलापिनस्त्वं वक्ष्यते। नाम वैशम्पायनस्य यः शिष्यः कलापि तस्मात् तु अण् तद् अग्रे वक्ष्यते। कलापिनोण् इति अग्रे वक्ष्यते। तत्रैव द्रक्ष्यामः। कथयति वैशम्पायनशिष्यः कलापि नाम वैशम्पायनस्य अयं शिष्यो भवति। कः? कलापि। अग्रे उच्यते तथा च कलाप्यन्तेवासिनां वैशम्पायनशिष्यत्वादेव सिद्धे। नाम कलापिनः अन्तेवासिनः ये वर्तन्ते, नाम कलापि यः वर्तते तस्य ये अन्तेवासिनः वर्तते नाम शिष्याः ये वर्तन्ते, तेषां वैशम्पायनशिष्यत्वादेव सिद्धे। तेपि वैशम्पायनस्य एव शिष्याः इति सिद्धं भवति खलु। यतः कलापिनः ये शिष्याः ते वैशम्पायनस्यापि शिष्यपरम्परायामेव अन्तर्भवन्ति। तेपि तस्य एव शिष्याः वर्तन्ते। वैशम्पायनः कलापिनः अन्तेवासिनां परमगुरुः वर्तते। कलापिनः शिष्याणां गुरुः कलापि, कलापिनोऽपि गुरुः वैशम्पायनः तेषां परमगुरुः नाम कलापिशिष्याणां परमगुरुः इत्युच्यते। तत्र कथयति तथा च कलाप्यन्तेवासिनां वैशम्पायनशिष्यत्वादेव सिद्धे पृथग्ग्रहणात्। पृथक्तया तत्र कलापिनः ग्रहणं कृतं वर्तते सूत्रे कलापिनः ग्रहणं सूत्रे पृथक्तया कृतं वर्तते इति कृत्वा तच्छिष्यशिष्याणां न ग्रहणमिति भाष्ये स्पष्टम् इति। एवं खलु। तच्छिष्यशिष्याणां एवं खलु। नाम वैशम्पायनस्य शिष्यस्य शिष्याणां न ग्रहणं। किन्निमित्तं न ग्रहणं? णिनि प्रत्ययस्य विधानार्थं वा? एवं खलु। कलाप्यन्तेवासिनां वैशम्पायनान्तशिष्यत्वादेव सिद्धे अस्तु पृथग्ग्रहणात्। नाम पृथक्तया कलापि शब्दस्य ग्रहणं कृतं। तच्छिष्यशिष्याणाम् आम् कलापिनः ये शिष्याः वर्तन्ते तेषामपि शिष्याणाम् अत्र ग्रहणं न भवति, न ग्रहणम् इति भाष्ये स्पष्टम्। एतदर्थं पृथक्तया कलापिनो ग्रहणं कृतं वर्तते। अन्यथा एषा शिष्यपरम्परा णिनि प्रत्ययप्रसङ्गे कलापिनः शिष्याणामपि शिष्येषु प्रसक्ता स्यात्, तत्र नापेक्षितमिति कृत्वा कलापिनः पृथग्ग्रहणं कृतमिति भाष्यकारेण तत्र भाष्ये सविस्तरम् उक्तं वर्तते। एवं किल। ततः अस्मिन् सूत्रे तु एतावानेव वर्तते विशेषः। इदानीम् अग्रिमं सूत्रम् अत्र वर्तते द्रष्टव्यम्। अग्रिमं च सूत्रं प्रकृते भवति एवं पुराणप्रोक्तेषु ब्राह्मणकल्पेषु इति। एवं खलु। तस्मिन् सूत्रे कति पदानि सन्ति इति वर्तते द्रष्टव्यम्। प्रकृतसूत्रे पुराणप्रोक्तेषु इति सप्तमी विभक्तेः बहुवचनान्तं वर्तते। ततः ब्राह्मणकल्पेषु इत्यपि सप्तमी विभक्तेः बहुवचनान्तम् एव रूपं भवति। ततः प्रकृते विग्रहः कर्तव्यः। आदौ पुराणप्रोक्तेषु इत्यस्य विग्रहं पश्यामः। पुराणेन प्रोक्ताः पुराणप्रोक्ताः तेषु पुराणप्रोक्तेषु पुराणेन अर्थात् प्राचीनेन, पुराणशब्दस्य अर्थः भवति प्राचीनं। पुराणेन प्रोक्ताः पुराणप्रोक्ताः तेषु पुराणप्रोक्तेषु तत्र
द्वितीयं पदं भवति ब्राह्मणकल्पेषु। तत्र ब्राह्मणानि च कल्पाश्च ब्राह्मणकल्पाः तेषु ब्राह्मणकल्पेषु एवं रीत्या विग्रहः कर्तव्यः। इतरेतरयोगद्वन्द्वसमासः अत्र भवति। एवं खलु। ततः प्रकृतसूत्रं प्रति किं किम् अनुवर्तते इति पश्यामः। काश्यपकौशिकाभ्यां ऋषिभ्यां णिनिः इत्यस्मात् सूत्रात् णिनिः इत्यनुवर्तते। ततः तेन प्रोक्तम् इति समग्रमपि सूत्रम् अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमात्वा शेषे एते अपि अत्र सर्वे अपि अनुवर्तन्ते। सम्यक्। ततः अर्थः कर्तव्यः। व्याख्याता किं कथयति तदपि एकवारं पश्यामः। तेन प्रोक्तम् इति णिनिः इति च अनुवर्तते। नाम तद् गतसूत्रेभ्यः इदमिदं सर्वम् अत्र अनुवर्तते। ततः मन्त्रव्यतिरिक्तवेदभागाः ब्राह्मणानि इत्युच्यते। नाम ब्राह्मणानि कानि सन्ति? ब्राह्मणेभ्यो भवद्भिः अत्र किं ग्राह्यं वर्तते तदेव अत्र उच्यते। मन्त्रव्यतिरिक्तवेदभागाः एवं खलु। मन्त्रात् भिन्नाः ये सन्ति वेदभागाः तानि ब्राह्मणानि इत्युच्यन्ते इति। नाम साक्षात् वेदग्रन्थाः ते न भवन्ति। मन्त्रभिन्नाः काचित् वेदव्याख्यापरकाः एव भागाः विशिष्टाः भागाः ये भवन्ति तानि अत्र ब्राह्मणानि इत्युच्यन्ते। एवं खलु। ततः बोधायनादिकल्पसूत्राणि कल्पाः। एवं किल। छन्दो तत्र पुराणप्रोक्तेषु ब्राह्मणकल्पेषु इति खलु उक्तम्। अतः तत्र ब्राह्मणशब्दः कः, ब्राह्मणशब्दस्य कः अर्थः इति आदौ बोधनीयं। तदनन्तरं कल्पः कः इति ततः बोधनीयम्। एवं खलु। ततः नाम एवं तर्हि कल्पो बोधितः। ब्राह्मणबोधायनादिकल्पसूत्राणि यथा ब्राह्मणकल्पेषु इत्युक्तम् अग्रे कथ्यते। तथा भूतेषु पुरातनमुनिप्रोक्तेषु ग्रन्थेषु वाच्येषु। नाम तथा भूतेषु नाम कथं भूतेषु इति चेत् तत्र ब्राह्मणकल्पेषु इति नाम ब्राह्मणग्रन्थाः वा स्युः कल्पग्रन्थाः वा स्युः इति उच्यते। तथा भूतेषु पुरातनमुनिप्रोक्तेषु ग्रन्थेषु नाम प्राक्तनैः मुनिभिः उक्ताः सन्ति ये ग्रन्थाः तेषु ग्रन्थेषु वाच्येषु तृतीयान्तात् णिनिः स्यादित्यर्थः। नाम तृतीयान्तात् पदात् णिनि इति प्रत्ययो भवति इति अस्य सूत्रस्य अर्थः अस्ति इति कथयति। एवं किल। तर्हि अस्माभिः ज्ञातं यत् तृतीयासमर्थप्रातिपदिकात् अथवा तृतीयान्तात् प्रातिपदिकात् यदि पुराणप्रोक्तब्राह्मणग्रन्थः अथवा कल्पग्रन्थः वा अभिधेयः भवति तर्हि प्रोक्तार्थे णिनि प्रत्ययः भवति इति सूत्रस्य कश्चन अर्थः तत्र भवति। एवं ततः कथयति तदाह किमाह तृतीयान्तादिति यत् प्रोक्तमिति मूले पश्यन्तु। तृतीयान्तात् प्रोक्तार्थे णिनिः स्यात्। यत् प्रोक्तं पुराणप्रोक्ताश्चेत् ब्राह्मणकल्पास्ते भवन्ति। यत् प्रोक्तं पुराणप्रोक्ताश्चेत्
प्रोक्ताः चेत् ब्राह्मणकल्पास्ते भवन्ति इति सूत्रार्थः उक्तः। तस्य च करणं कृत्वा पूर्वम् अस्माभिः व्याख्यानं दृष्टमेव, अधुनापि कर्तुं शक्यते। नाम तृतीयान्तार्थप्रोक्तार्थे णिनिः भवति इति अर्थः दृश्यते साक्षात्। तत्र अन्यानि अपि अर्थानि, अन्येपि अर्थाः के योजनीयाः? नाम यत् प्रोक्तं पुराणप्रोक्ताश्चेत् ब्राह्मणकल्पास्ते भवन्ति इति। एवं खलु? तर्हि तत्र उदाहरणम् अधुना द्रष्टव्यं वर्तते। तत्र व्याख्यातरा किमपि उच्यमानमस्ति आदौ, तृतीयान्तादिति यत् प्रोक्तमिति तत्र कथयति। सामान्याभिप्रायम् एकवचनम्, एवं खलु? मूले पश्यन्तु, यत् प्रोक्तं पुराणप्रोक्ताः। कथं यत् प्रोक्तं पुराणप्रोक्ताः इति? यत् प्रोक्तं पुराणप्रोक्तम् इति तत्र वस्तुतः वक्तव्यं नैव। यत् प्रोक्तं पुराणप्रोक्ताः इत्युक्तं वर्तते। तर्हि यत् प्रोक्ताः पुराणप्रोक्ताः इति खलु वक्तव्यं, परन्तु प्रकृते तु यत् प्रोक्तं पुराणप्रोक्ताः इति उच्यते। कथं तर्हि विभक्तिभेदः? यत् प्रोक्तम् इत्यत्र प्रथमाविभक्तिः श्रूयते, पुराणप्रोक्ताः इत्यत्र तु प्रथमा बहुवचनं श्रूयते। अतः तत्र कथं विभक्तिभेदः? एकवचनं विशेषणे वर्तते, विशेष्ये तु तत्र पुराणप्रोक्ताः, अथवा द्वयमपि इदं विशेषणं। तर्हि एकत्र पुराणप्रोक्तमिति एकवचनं, पुराणप्रोक्ताः इति अपरत्र बहुवचनम् इत्येवं कथम् इति जिज्ञासा खलु जायते। तत्र समाधाने कथयति, सामान्याभिप्रायम् एकवचनं। नाम अत्र सामान्याभिप्रायं पुरस्कृत्य एकवचनान्तता उक्ता वर्तते इति। ततः कथयति, प्रत्ययाभिप्रायं यत् प्रोक्तं तत् पुरातनमुनिप्रोक्तब्राह्मणकल्पात्मकं चेदिति यावत् इति। प्रत्ययाभिधेयं यत् प्रोक्तं, नाम यः प्रत्ययः विधास्यते तेन प्रत्ययेन अत्र अभिधेयं यद्वर्तते, तेन यत् प्रोक्तं पुरातनमुनिप्रोक्तब्राह्मणकल्पात्मकं चेदिति यावत् इति। नाम प्रकृते यः प्रत्ययः वक्ष्यते, सः प्रत्ययः यस्मिन् अर्थे उक्तः वर्तते, तस्मात् तत्र यः अर्थः समुदेति स च कः? तदेव यत् प्रोक्तं यत् पुरातनमुनिप्रोक्तब्राह्मणकल्पात्मकं चेत् इति। तदेव सूत्रार्थस्य एव एषा स्पष्टता क्रियमाणा वर्तते। तृतीयान्तात् समर्थात् प्रातिपदिकात् पुराणप्रोक्तब्राह्मणग्रन्थः अथवा कल्पप्रोक्तः वा यदि अभिधेयो भवति, तर्हि तस्मात् तत्र णिनि प्रत्ययः भवति। समीचीनं। तत्र अग्रे उदाह्रियते, पुराणेन चिरन्तनेन मुनिना प्रोक्ताः इति। सूत्रार्थस्तु मूले उक्तः किं? तृतीयान्तात् प्रोक्तार्थेन प्रत्ययः यत् प्रोक्तं पुराणप्रोक्ताश्चेत् ब्राह्मणकल्पास्ते भवन्ति इति। अग्रे इदानीम् उदाहरणं प्रस्तूयते, पुराणेन चिरन्तनेन मुनिना प्रोक्ताः इति। पुराणेन इत्यस्य अर्थं करोति तत्र किं? चिरन्तनेन, चिरन्तनः कश्चन मुनिः, तेन प्रोक्ताः इति कथयति। ब्राह्मणे उदाहरति, व्याख्या कथयति।
ततः पूर्वं किम् उक्तवान्? पुराणप्रोक्तम् इत्येतद् व्याचष्टे। पुराणप्रोक्तम् इत्यस्य व्याख्यानं करोति इत्यर्थः। किं पुराणेन इति, पुराणेन उदाहरति भल्लु भाल्लविन इति। व्याचष्टे, व्याचष्टे नाम व्याख्यानं करोति इत्यर्थः। एवं खलु? तर्हि उदाहरणमस्ति पुराणेन चिन्तनेन मुनिना प्रोक्ताः इति। किं तत्र उदाहरणं? भल्लु भाल्लविनः इति। नाम अग्रे कथयति ब्राह्मणे उदाहरति, नाम पुराणेन चिन्तनेन मुनिना प्रोक्ताः इत्यस्मिन् अर्थे ब्राह्मणे उदाहरति इत्यर्थः। एवं खलु? नाम भल्लुः कश्चन वर्तते ऋषिः, तेन प्रोक्ताः ये ब्राह्मणग्रन्थाः तान् अधीयते ये, ते के? भाल्लविनः इति अर्थः। तदेव अग्रे च कथयन्नस्ति। भल्लु इति प्रकृतिनिर्देशः, न मूले भल्लु इति प्रकृतेः निर्देशः कृतः वर्तते। रूपं तु किं साधनीं? भाल्लविनः। तदेव अग्रे विग्रहम् अपि कृत्वा दर्शयति। भल्लुना पुरातनमुनिना, नाम कश्चन पुरातनमुनिः वर्तते, यतः सूत्रस्यापि अपेक्षा पूर्तिन्नेया खलु, प्रोक्तान् ब्राह्मणभागान् अधीयते इत्यर्थे प्रोक्ताण्निनिः। तर्हि भल्लुक् इत्यस्मात् शब्दात् तेन प्रोक्तम् इत्यस्मिन् अर्थे अणिनि इति प्रत्ययो भवति इति। ततः अग्रे उच्यते भाल्लविन् शब्दात् अध्येत्रणः लुकि। नाम भल्लु शब्दात् अणिनि सति कः शब्दः सिद्धः भवति? भाल्लविन्। एवं खलु? आदिवृद्धिगुणादिकं भवति, और्गुणः इत्यादिकं। भाल्लविन् तत्र अग्रे कथयति भाल्लविन् शब्दात् अध्येत्रणः लुकि। अध्येत्रण केन प्रोक्ता? लुक् इत्यनेन। अध्येत्रणः लुकि भाल्लविन् इति रूपमिति भावः। भाल्लविन इति रूपं सिद्ध्यति, यच्च मूले पश्यन्तु उपरि एकमेव रूपं दत्तं वर्तते। एवं किल? अग्रे कथयति ब्राह्मणे उदाहरणान्तरमाह इति। कथयति नाम ब्राह्मणे एव तत्र अन्यदुदाहरणम् इदानीं कथयन्नस्ति इति। तच्च किम् उदाहरणं? तदस्ति अधुना द्रष्टव्यम्। शाट्यायनः, शाट्यायिनः इति। तर्हि तत्र कथयति शाट्यायन इति प्रकृतिनिर्देशः। शाट्यायन इति केवलायाः प्रकृतेः एव निर्देशो वर्तते। कथयति शाट्यायन पुरातनमुनिना प्रोक्तान् ब्राह्मणभागान् अधीयते इत्यर्थे प्रोक्तार्थनिनि प्रत्यये शाट्यायनिन् शब्दात् अध्येत्रणो लुकि शाट्यायनी इति रूपम् इत्यर्थः। सम्यक्। नाम शाट्यायनी इत्यस्य रूपसिद्धिः क्रियमाणा अस्ति, तावदेव। शाट्यायनेन पुरातनमुनिना प्रोक्तान् ब्राह्मणग्रन्थान् अधीयते इति विग्रहः कर्तव्यः। तर्हि तत्र शाट्यायन इत्यस्मात् शब्दात् प्रोक्तार्थे णिनि प्रत्ययः विधातव्यः। कः शब्दः सिद्धः भवति? शाट्यायनिन्। तस्मात् शब्दात् अध्येत्राणः लुकि, अध्येत्राणः लुग् भवति। शाट्यायिनः इति रूपं सिद्धं भवति। सम्यक्। ततः कल्प इति व्याख्याता कथयति उदाह्रियते इति शेषः इति। ब्राह्मणकल्पेषु, नाम ब्राह्मणविषये उदाहरणं दत्तम्, इदानीं कल्पविषये उदाह्रियते। तर्हि पिङ्गपैङ्गीकल्पः इत्युच्यते।
मूले पश्यन्तु, पिङ्ग तदनन्तरं पैङ्गीकल्पः इति उक्तवान्। कथयति पिङ्गेति प्रकृतिनिर्देशः, नाम मूले पिङ्ग इत्यनेन प्रकृतेः निर्देशः अवगन्तव्यः, सः प्रकृतेः निर्देशो वर्तते इति। नाम पिङ्ग इति प्रकृतिः वर्तते, अत्र मूलप्रकृतिः इति। तत्र उच्यते पिङ्गेन पुरातनमुनिना, यतः पुराणप्रोक्तेषु इति अर्थः खलु, इति अर्थमपि स्वीकृत्य अस्माभिः अग्रे गन्तव्यं खलु। विग्रहे तादृशः अर्थः निवेशनीयः। अतः कथयति पिङ्गेन पुरातनमुनिना प्रोक्तः कश्चन वेदः अथवा कश्चन भागः, वेदभागः वा कल्पभागः, एवं कल्पः पिङ्गेन पुरातनमुनिना प्रोक्तः इत्यर्थे णिनौ रूपं, नाम णिनि प्रत्यये सति रूपं। कः णिनिः, किं रूपं? पिङ्गी इति। एवं खलु। छन्दोब्राह्मणानि च तद्विषयाणि इति अध्येतृप्रत्ययान्तत्वनियमस्तु कल्पेषु न सर्वत्र प्रवर्तते इति छन्दोब्राह्मणानि इति सूत्रे भाष्ये स्पष्टम्। एवं नाम प्रकृते पिङ्गेन प्रोक्तम् अधीयते इत्येव विग्रहः कर्तव्यः इति तत्र आवश्यकं नास्ति, नाम सार्वत्रिकः नियमः सः नास्ति। एवं खलु। पूर्वं तु तादृशः विग्रहः कृतः, भल्लुना पुरातनमुनिना प्रोक्तान् ब्राह्मणभागान् अधीयते ते भाल्लविनः इति। प्रकृते तु पिङ्गेन प्रोक्तं पैङ्गी इत्युच्यते। एवं खलु। णिनि प्रत्यये सति आदिवृद्धिः भवति, पिङ्ग इत्यत्र अकारस्य लोपः, इन् इति अवशिष्यते, पैङ्गिन् इति लभ्यते। तस्य प्रथमाविभक्तेः एकवचने पैङ्गी इति रूपं भवति इत्येवं किल। तत्रैव इदमस्ति उच्यमानं, नाम तत्र किमर्थं न अत्र तर्हि विग्रहः एवमपि क्रियेत? कथं? पिङ्गेन प्रोक्तम् अधीयते इति विग्रहः कुतः न कृतः? नाम कल्पेषु, नाम कल्पविषये तद्विषयता सर्वत्र न प्रवर्तते इति भाष्यकारेण उक्तं वर्तते। छन्दोब्राह्मणानि च तद्विषयाणि इत्यत्र उक्तं वर्तते। अतः तादृशः एव अर्थः अत्र कर्तव्यः इति नापेक्षितम्। अतः एव सामान्येन तत्र मूले उक्तं किं पैङ्गी इति, तावदेव। कल्पे पिङ्गः पैङ्गी इति। परन्तु व्याख्यायां भाल्लविनः इत्यादिषु तु अस्माभिः स एव तथैव विग्रहः कृतः। भल्लुना प्रोक्तम् अधीयते इति भाल्लविनः इति। तत्र प्रोक्तार् लुक् इत्यनेन लुक् अपि भवति। णिनि प्रत्यये सति तु भाल्लविन शब्दात् बहुवचने भाल्लविनः इति तु सिद्ध्यत्येव। अपि च ब्राह्मणग्रन्थः सः इत्यपि तत्र अवगन्तव्यम्। इति ततः अग्रे किम् अस्ति? याज्ञवल्कानि ब्राह्मणानि इति तत्र मूले कथयति। पुराण इति किम्? पुराणप्रोक्तेषु, नाम पुरातनेन केनचन मुनिना उक्तं स्यात्। आधुनिकेन अथवा यस्य पुरातनत्वं नास्ति, तेन यद् उक्तं नास्ति, तेन यद् उक्तं वर्तते तत्र णिनिः न भवति इति तदेव कथयन्नस्ति। पुराण इति किं? पुराणशब्दात् पुरातन इति अर्थः खलु गृहीतः वर्तते, अतः तदपि बुद्धौ स्थापनीयम्। तर्हि पुरातन इति किं? तत्र कथयति याज्ञवल्कानि ब्राह्मणानि। कथयति याज्ञवल्क्येन प्रोक्तानि इत्यर्थः इति। कानि?
इमानि ब्राह्मणानि तर्हि तानि याज्ञवल्कानि भवन्ति। तत्र याज्ञवल्क्य इत्यस्मात् शब्दात् णिनि प्रत्ययः न भवति। केन? पुराणप्रोक्तेषु ब्राह्मणकल्पेषु इत्यनेन। कुतः न भवति? यतोहि याज्ञवल्क्य इति यः मुनिः सः पुराणः नास्ति, नाम पुरातनः नास्ति, आधुनिकः अस्ति। यतः तत्र महाभारतादिग्रन्थानाम् अनुसारेण याज्ञवल्क्यः तथा प्राचीनः मुनिः नास्ति। त्रिभरद्वाज आदिसदृशः सदृशप्राचीनत्वं तस्य नास्ति। अतः प्रकृते तेन प्रोक्तम् इत्यस्मिन् अर्थे णिनि प्रत्ययः न भवति, परन्तु औत्सर्गिकः अणेव भवति। अतः याज्ञवल्क्य अण, याज्ञवल्क्य अण इत्यत्र तद् याज्ञवल्क्य इत्यत्र अकारस्य लोपः भवति। ततः आपत्यस्य च तद्धितेनात् इत्यनेन सूत्रेण यकारस्यापि लोपः भवति। याज्ञवल्क् याज्ञवल्क आदिवृद्धिस्तु पर्जन्यवल्लक्षणप्रवृत्त्या ज्ञेयः। याज्ञवल्क्य। अग्रे आश्मरथः कल्प इति, इदमपि प्रत्युदाहरणं पुराण इति किम् इति सम्बद्धमेव इति भाति। पश्यामः। आश्मरथ्येन प्रोक्तः इत्यर्थः। आश्मरथ्यः कश्चन मुनिः, तेन प्रोक्तः आश्मरथः। सत्यं सत्यम्, अयमपि पुराणः मुनिः न, नाम पुरातनः मुनिः न इति कृत्वा अस्मादपि तेन प्रोक्तम् इत्यस्मिन् अर्थे णिनिः न भवति इत्यर्थः। समीचीनं। ततः कथयति यलोप इति, नाम तदेव अणि आपत्यस्य च तद्धितेनाति इति यलोपः। तच्च सूत्रम् अस्माभिः पूर्वं पठितमेव वर्तते। कथयति यज्ञवल्क अश्वरथशब्दौ कण्वादी ताभ्यां ययन्ताभ्याम् अणि, नाम कण्वादिगणे एतौ पठितौ स्तः। अतः प्रकृते ञञ् प्रत्ययान्तता एतेषां भवति। यज्ञवल्क ञञ्, याज्ञवल्क्य इति रूपं भवति। अश्वरथ ञञ्, आश्वरथ्य इति भवति। एवं खलु? तत्र सूत्रं पठितं खलु अस्माभिः, कण्वादिभ्यो गोत्रे इति चिन्तयामि, तदेव किल? किं तेन सूत्रेण उच्यते इति चेत् एभ्यः गोत्रप्रत्ययान्तेभ्यः अण स्यात्, गोत्रप्रत्ययान्तेभ्यः अण् इत्युच्यते। तर्हि गोत्रप्रत्ययान्तता खलु आदौ सम्पादनीया। गोत्रप्रत्ययान्तता यदि सम्पादनीया तर्हि गोत्रे प्रत्ययार्थे कश्चन प्रत्ययः अत्र विधेयः। स च प्रत्ययः गर्गादित्वात् ञञ् विधेयः इति तत्र अवधानं कर्तव्यं। तर्हि कण्वादिभ्यो गोत्रे इत्यनेन ञञ् न, ञञ् तु यज्ञवल्कशब्दात् अश्वरथशब्दात् च गोत्रार्थे तत्र गर्गादिभ्यो ञञ् इत्यनेन कर्तव्यः। ततः कण्वादिभ्यो गोत्रे इत्यनेन गोत्रान्तात् ञञ् अण् इति प्रत्ययः विधेयः प्रकृते। तदेव कथयति ताभ्यां ययन्ताभ्याम् अणि आपत्यस्य च तद्धितेनाति इति यलोप इत्यर्थः। अणि विवक्षते सति पठितेन प्राक्तनेन सूत्रेण आपत्यस्य तद्धितेनातितेन यकारस्य लोपो भवति। अतः तत्र याज्ञवल्कानि अथवा आश्मरथः कल्पः इति रूपं भवति, इति रूपद्वयं भवति इति। उभौ अपि एतौ ऋषि अथवा मुनि प्राचीनौ न स्तः इति कृत्वा प्रकृते णिनिर्न भवति। णिनिः इति प्रत्ययो न भवति इत्यर्थः। ततः
अग्रे कथयति याज्ञवल्क्य आश्मरथ्यौ आधुनिकौ इत्यभिमानः नाम एवं रीत्या मन्यते, एवं रीत्या अभिमन्यते। नाम एतौ आधुनिकौ स्तः, एतौ तथा प्राचीनौ न स्तः। महाभारतकालात् अनन्तरं यद्यद् जायते अथवा यद्यद् भवति तद् आधुनिकत्वेन परिगण्यते, ततः प्राक्तनं प्राचीनत्वेन परिगण्यते इत्यपि केचन। कथयति भाष्ये तु शाट्यायनादितुल्यकालत्वात् याज्ञवल्क्यादिभ्यः णिनिप्रतिषेधः इति तद्विषयताचनेति वचनद्वयम् आरब्धम् इत्यास्तां तावत् इति भाष्ये एवं रीत्या उक्तं वर्तते। नाम शाट्यायनादिकालतुल्यत्वं वर्तते केषां याज्ञवल्क्यादीनाम् आदिशब्देन आश्मरथ्य ऋषिः अपि ग्राह्यः। अतः णिनिप्रतिषेधः, अतः अत्र णिनिः नोच्यते। कुतः? पुराणप्रोक्तत्वम् अत्र न गम्यते, अथवा अनयोः ऋष्योः मुनिनोः पुराणप्रोक्तत्वं न गम्यते, मुन्योः पुराणप्रोक्तत्वं न गम्यते। अतः तद्विषयतापि न भवति। नाम छन्दो ब्राह्मणानि च तद्विषयाणि, तद्विषयता च न इति वचनद्वयं भाष्ये आरब्धम् इत्यास्तां तावत्। नाम अलम् एतावता विचारेण प्रकृते। सम्यक्। ततः एतत् सूत्रगतः एतावानेव अत्र विशेषः अस्ति। ततः अग्रिमं सूत्रम् इदानीं पठनीयम् अस्ति। व्याख्याता अग्रिमं सूत्रं त्यक्तवान् अस्ति, परन्तु अस्माभिः अग्रिमं सूत्रं विचार्यते। किं कथयति चेत् अग्रिमं सूत्रं किम् अस्ति चेत् शौनकादिभ्यश्छन्दसि इति। शौनकादिभ्यः पञ्चमी विभक्तेः बहुजनान्तम् इदं रूपं भवति। छन्दसि, छन्दसि इति सप्तम्यन्तं, छन्दस् इति शब्दस्य सप्तमी विभक्तेः एकवचने भवति छन्दस् इति शब्दस्य। तत्र शौनकादिभ्यः इत्यत्र विग्रहः ज्ञेयः। शौनकः आदिः येषां ते शौनकादयः तेभ्यः शौनकादिभ्यः, एवं खलु। तत्र काश्यपकौशिकाभ्यां ऋषिभ्यां णिनिः इत्यस्मात् सूत्रात् णिनिः इत्यनुवर्तते, तेन प्रोक्तमिति सूत्रमनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे ये तत्सर्वमपि अत्र लभ्यते। ततः सूत्रार्थः ज्ञेयः। मूले कथयति किं? छन्दस्यभिधेये एभ्यो णिनिः, शौनकादिभ्यश्छन्दसि इति खलु उक्तम्। तर्हि तृतीयासमर्थशब्दाः अथवा तृतीयान्तप्रातिपदिकानि यानि वर्तन्ते शौनकादिगणपठितानि, तेभ्यः तेन प्रोक्तमित्यस्मिन् अर्थे वेदविषये गम्यमाने, नाम छन्दोविषये गम्यमाने णिनि प्रत्ययो भवति इति अर्थः। तद्विषयता अत्रापि वर्तते। छन्दो ब्राह्मणानि च तद्विषयाणि इति विषयः अत्रापि अस्त्येव इत्यर्थः। तर्हि ततः इति सूत्रार्थः। उदाहरणं द्रष्टव्यं, परन्तु ततः पूर्वं शौनकादिगणे के शब्दाः पठिताः तान् शब्दान् सकृत् पठामः। शौनक, वाजसनेय, शारङ्गरव, शानेय, शाष्पेय, खाडायन, स्तम्भ, स्कन्ध, देवदर्शन, रज्जुभार, रज्जुकण्ठ, कठशाठ, कषाय, तल, तण्ड, पुरुषांसक, अश्वपेज एते शब्दाः शौनकादिगणे पठिताः। तत्रोदाहरति। शौनकेन प्रोक्तमधीयते शौनकिनः
किमपि नास्ति। शौनकशब्दात् णिनि, णिनि प्रत्ययान्ताच्च अध्येतृवेद् त्रण, तस्य च अध्येतृवेद् त्रणः प्रोक्तः लुक् इत्यनेन लुकु। एवं खलु। अतः तत्र शौनकिनः इति रूपं भवति सिद्धम्। अग्रे अस्मिन् सूत्रे एतावानेव विशेषः। अन्यानि उदाहरणानि च साधयितुं शक्यन्ते। वाजसनेयिनः, शारङ्गरवीणः, शानेयिनः, शाष्पेयिनः, खाडायिनः इत्यादीनि अपि, खाडायनिनः इत्यादीनि अन्यानि अपि रूपाणि गणे विद्यमानेभ्यः शब्देभ्यः णिनि प्रत्ययविधानेन साधयितुं शक्यन्ते। सम्यक्। अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते कठचरका लुकु इति। सूत्रस्य पदच्छेदः कठचरकात् इति एकं पदं पञ्चमीविभक्तेः एकवचनान्तं भवति। लुकु, लुक् इति प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र कठश्च चरकश्च, कठचरकं समाहारद्वन्द्वो भवति, तस्मात् कठचरकात् लुक्, लुक् इति प्रथमान्तं भवति। प्रकृतसूत्रं प्रति तेन प्रोक्तम् इत्यनुवर्तते। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिका तथिताः समर्थानां प्रथमाद्वा शेषे एतत् सर्वमपि अनुवर्तते। सूत्रार्थः कर्तव्यः। कथयति मूले पश्यन्तु। आभ्यां प्रोक्तप्रत्ययस्य लुक् स्यात्। कठशब्दः पूर्वं वैशम्पायनशिष्येषु परिगणितः खलु। चरकस्तु नासीत् खलु। नवशिष्याः तस्य परिगणिताः खलु। के आलम्बिः, कलिङ्गः, कमलः, ऋचावः, आरुणिः, ताण्ड्यः, श्यामायनः, कटः, कलापी इति। कलापिनः चत्वारः शिष्याः परिगणिताः खलु। ते के? कलापिनः अपि चत्वारः शिष्याः पठिताः क्वचित्। हरिद्रुर्नाम कलापिनः शिष्यः। हरिद्रुः, छगली, तुम्बुरुः, उलपा। अस्तु अस्तु अस्तु। चरकाः न कलापिनः शिष्यः वर्तते न च वैशम्पायनस्य। तथापि तस्य अत्र पृथक् प्रयोजनम् आदाय ग्रहणं कृतं वर्तते। ततोपि सोऽपि ऋषिवाचक एव, परन्तु ततोपि नापेक्षितः कः णिनिः अथवा प्रोक्तप्रत्ययः यः कोऽपि नापेक्षितः तस्य लुक् भवति। तदेव अस्य सूत्रस्य अर्थः कः। मूले पश्यन्तु। आभ्यां प्रोक्तप्रत्ययस्य लुक् स्यात्। व्याख्याता किं कथयति तदपि द्रष्टव्यं। कथयति वैशम्पायनान्त्यवासित्वलक्षणिनेर्लुक्। कस्मात्? कठ इत्यस्मात्। कलापि वैशम्पायनान्त्यवासिभ्यश्च इत्यनेन सूत्रेण तेन प्रोक्तम् इत्यस्मिन् अर्थे कठेन प्रोक्तम् इत्यत्र कठ इति तृतीयान्तात् णिनि प्रत्ययः भवति। कलापि वैशम्पायनान्त्यवासिभ्यश्च पूर्वमुक्तं खलु। तस्मात् कठचरकात् लुक् इति वक्ष्यते। सः लुक् अधुना उच्यमानः वर्तते। नाम कठाल् लुक् वक्ष्यते, सः अधुना उच्यमानः अस्ति। णिनि प्रत्ययो भवति कठ णिनि, तस्य लुक् केन? कठचरकात् लुक् इत्यनेन। सम्यक्। ततः अध्येत्रण आयाति, नाम तदधीते तद्वेद इत्यनेन अध्येत्रणस्तु प्रोक्ताल् लुक् इति लुक्। अध्येत्रणः इत्यनेन इत्यस्य प्रोक्ताल् इत्यनेन लुक् भवति। तर्हि किमवशिष्यते? कठ इत्येव अवशिष्यते। तस्य बहुवचने कठाः इति रूपं भवति। एवं किल। अग्रे
चरका इति मूले चरकाः इत्यपि खलु उदाहृतं तत्र कथयति चरकेण प्रोक्तम् अधीयते इत्यर्थः कथयति तर्हि चरकेण प्रोक्तम् अधीयते इत्यस्मिन् अर्थे चरक इति शब्दात् तेन प्रोक्तम् इत्यस्मिन् अर्थे अण केन तेन प्रोक्तम् इत्यनेन अयञ्चाण् तेन प्रोक्ताण् कथयति प्रोक्ताणोनेन लुकि नाम प्रोक्ताणः अनेन लुक् केन कठचरकार् लुक् अध्येत्रणः प्रोक्तार् लुक् ततः यः अध्येत्रण अपि अत्र आगच्छत्येव तदधीते तद्वेद कथं छन्दो विषयाणि च तद् छन्दो ब्राह्मणानि च तद्विषयाणि इति नियमानुसारेण अतः अध्येत्रणः प्रोक्तार् लुक् इत्यनेन लुक् भवति इति सम्यक् किमवशिष्यते चरक इत्येव अवशिष्यते तस्य बहुवचने चरकाः इति रूपं भवति सम्यक् अग्रे पूर्वमुक्तं कलापिनस्तु अणवक्ष्यते वैशम्पायन शिष्यः यः अस्ति कलापि तेन प्रोक्तम् अधीयते इत्यस्मिन् अर्थे तेन प्रोक्तम् इत्यस्मिन् अर्थे णिनिन अणवक्ष्यते इति पूर्वमुक्तं खलु तत् सूत्रम् इदानीम् अस्ति उपस्थितम् कथयति सूत्रमस्ति कलापिनोण् इति सूत्रे द्वे पदे स्तः कलापिनः पञ्चमी विभक्तेः एकवचनं भवति कलापिन् इति शब्दस्य अण् इति प्रथमान्तं भवति एवं खलु नाम विधीयमानं प्रथमान्तं भवति ततः प्रकृतसूत्रं प्रति तेन प्रोक्तम् इत्यनुवर्तते प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः समर्थानां प्रथमाद्वा शेषे इति च अनुवर्तते सम्यक् कथयति व्याख्याता किं कथयति तत् पश्यामः वैशम्पायनशिष्यत्वात् प्राप्तस्य णिनेरपवादः इति वैशम्पायनस्य शिष्यः खलु कलापि अतः कलापि वैशम्पायनान्तिभ्यः कलापि वैशम्पायनान्त्यवासिभ्यश्च इत्यनेन सूत्रेण प्रकृतिर्णिनिः प्राप्तः एवं खलु परन्तु सः णिनिः कलापिन् शब्दात् नापेक्षितः तत् तं णिनिं प्रबाद्य प्रकृते अण् प्रवर्तते सम्यक् किमुदाह्रियते कलापाः इत्युदाह्रियते कथयति कलापिन् शब्दात् अणि टिलोपे केन नस्तद्धिते इत्यनेन खलु कलापशब्दात् अध्येतृप्रत्ययस्य छस्य लुगिति भावः इति एवं खलु अध्येतृप्रत्ययः यः छ अत्र प्राप्तः भवति कालापिति सिद्धः भवति अणि सति कालापिति खलु सिद्धः भवति कलापिन् शब्दात् अणि कलापिना प्रोक्तं कालापम् इति खलु उच्यते प्रोक्तार्थे तत्र णिनि न भवति अणेव भवति अतः कालापशब्दः तर्हि वृद्धसंज्ञकश्चेत् तर्हि वृद्धसंज्ञकात् अस्मात् तदधीते तद्वेद इत्यनेन अध्येतृवेदितृ अण् अपि भवति खलु क्षन्तव्य अण् न भवति अत्र छ प्रत्ययः भवति कुतः कालापि इत्यस्य शब्दस्य वृद्धसंज्ञत्वात् छस्य लुगिति भावः इति कथयति व्याख्याता तस्य लुग् भवति केन प्रोक्ता लुक् इत्यनेन अत्र सन्ति अन्येपि विचाराः विशिष्टाः तान् विचारान् वयम् अग्रिमे पाठे द्रक्ष्यामः पाठस्यास्य तावत् अत्रैव उपसंहरणं क्रियते मङ्गलं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च तद्धितेषु शैषिकप्रकरणस्यास्य अस्माकं क्रमे
तत्र त्रयस्त्रिंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।